द्वौ विषयौ स्तः। एकः विषयः भवति ई-लैब्ररी, द्वितीयः विषयः पवन् महोदयेन निरूप्यते लिनक्स् एवं अन्यान्य टूल्स् तेषाम् इन्स्टालेशन् कथं करणीयम्। तत्र प्रथमतः अहम् ई-लैब्ररी विषये किञ्चित् वदामि। तत्र प्रथमतः किञ्चित् प्रदर्शयामि। यावता कालेन ई-लैब्ररी सर्वेषु यन्त्रेषु स्थाप्यते, तदनन्तरं वयं तस्य प्रयोगं कुर्मः। इदानीं लैब्ररी वयं जानीमः, लैब्ररी मध्ये एव उपविशामः। तत्र कियान् क्लेशः वर्तते एकस्य ग्रन्थालयस्य स्थापने, पुस्तकानां संरक्षणे। एकं पुस्तकम् एकदा एकेनैव स्वीकर्तुं शक्यं। यदि वयं किञ्चित् अन्वेष्टुमिच्छामः तर्हि यदि वयं जानीमः तर्ह्येव अन्तः गन्तुं शक्नुमः। ई-लैब्ररी, तत्र ई वर्णः एलेक्ट्रानिक् इति शब्दस्य संक्षिप्तरूपः। एवञ्च सङ्गणके टङ्कयित्वा स्थापितानां ग्रन्थानाम् आलयः ई-ग्रन्थालयः इति कथ्यते। तत्र सङ्गणके विद्यमानासु सञ्चिकासु नाम फैल्सु नैकप्रकाराः सन्ति। टेक्स्ट् फैल् भवति, यत् भवद्भिः ह्यः टङ्कितं, कारक ट्यागिङ्ग् इत्यादि कृतं, यस्य अन्तः तत्रैव साक्षात् टङ्कनं सर्च् इत्यादि कर्तुं शक्यते। तत् टेक्स्ट् फैल्, अन्ते .txt इति भवति। तादृशग्रन्थाः भवन्ति चेत् अत्यन्तं सौकर्यं भवति। अन्यविधाः सञ्चिकाः भवन्ति PDF। जानन्ति वा? के न जानन्ति हस्तं तोले PDF सर्वे जानन्ति। PDF फैल्स् भवन्ति, अनन्तरं JPEG इति भवन्ति, तान् साक्षात् चित्ररूपः। यदि वयं किञ्चित् स्केन् कुर्मः, इदानीं टङ्कनस्य अवकाशः नास्ति, अतः सर्वं स्केन् कृत्वा स्थाप्यते। तादृशाः अपि ग्रन्थाः ग्रन्थालये भवितुमर्हन्ति। परन्तु एतेषु त्रिविधेषु ग्रन्थेषु आनुकूल्यं न समानं। तत् वयम् अग्रे पश्यामः। इदानीं भवतां यन्त्रेष्वपि फोल्डर् स्थाप्यते ई-ग्रन्थालयः इति। अत्र किं कृतम्, अन्तर्जाले बहवः संस्कृतप्रेमिणः बहोः कालात् बहून् ग्रन्थान् टङ्कयित्वा स्थापितवन्तः। तत्र sanskrit-documents.org इति वर्तते, तत्र बहवः ग्रन्थाः वर्तन्ते। अत्र महोदयः यः वर्तते तस्य संस्कृत पोर्टल् इति वर्तते, तत्र गच्छामश्चेत् प्रायः सर्वेषां लिङ्क्स् तत्र सन्ति। भवतु तत्र गत्वा ये ग्रन्थाः लभ्यन्ते ते ग्रन्थाः अत्र स्थापिताः सन्ति। अत्र कियन्तः ग्रन्थाः वर्तन्ते इति वयं न जानीमः, परन्तु अत्र प्रापर्टीस् गत्वा पश्यामश्चेत् तत्र 3,000 सञ्चिकाः सन्ति। नाम महाभारतस्य प्रत्येकं पर्वणः प्रत्येकसञ्चिका स्यात्। आहत्य 3,000 सञ्चिकाः, 1,000पर्यन्तम् अथवा 500पर्यन्तं ग्रन्थाः अत्र भवेयुः। तत् स्पष्टतया न ज्ञायते। इदानीं पश्यतु, केवलं एतावति स्थले वयं स्वीकृत्य यत्र तत्र गन्तुं शक्नुमः। तस्य सविधे स्थापनेन यदा कदाचित् यत्किमपि तस्य मार्गणं कर्तुं, यस्य कस्यापि मार्गणं कर्तुं शक्यते। इदानीम् अन्तः सर्वदा यथा गम्यते तथा अत्रापि अत्र कानिचित् फोल्डर्स् सन्ति, एवं टेक्स्ट् फैल्स् सन्ति। अत्र महेश योगी यूनिवर्सिटी इति किञ्चित् वर्तते, ततः अवारोपितं डौन्लोड् कृतं वर्तते। मॉनिर् विलियम्स् डिक्षनरी वर्तते, संस्कृत कंप्यूटर् सम्बन्धी काश्चन सञ्चिकाः, संस्कृत डाक्युमेण्ट्स् इति यदुक्तं ततः अवारोपिताः सञ्चिकाः सन्ति। तत्र प्रायः सर्वाः सञ्चिकाः PDF रूपेण सन्ति, PDF अथवा एतेषु। अत्र ये ग्रन्थाः दृश्यन्ते, यथा अत्र दशोपनिषदः,
एतत् टेक्स्ट् फैल् वर्तते, समग्रमहाभारतं वर्तते, रामायणं वर्तते, एवम् अत्र लिस्ट् आफ् फैल्स् इति वर्तते। इदानीम् अस्माकं सविधे कश्चन ग्रन्थः वर्तते वा न वा इति द्रष्टुं नैके मार्गाः सन्ति। आनुकूल्याय सर्वे ग्रन्थाः अत्र एकत्र स्थापिताः सन्ति। एतत् टेक्स्ट् फैल् वर्तते। अस्य उद्घाटनानन्तरं सर्च् करणीयम्। इदानीं कञ्चन ग्रन्थं वदन्तु, कस्यचित् ग्रन्थस्य नाम वदन्तु, सः ग्रन्थः अत्र वर्तते वा न वा इति पश्यामः। अभिज्ञानशाकुन्तलम्, नाट् फौण्ड्, अभिज्ञानशाकुन्तलं नास्ति, मेघदूतम्। अत्र प्रायः किमस्ति, वेदाङ्गसम्बन्धिनः मूलग्रन्थाः एव अधिकतया सन्ति, अलङ्कारग्रन्थाः न सन्ति। वर्तते, मेघदूतं वर्तते, शाकुन्तल इति वर्तते, अभिज्ञान इति नामान्तरम्। अतः अत्र पश्यन्तु, सर्च् करणसन्दर्भे समग्रं नाम न लेख्यं। यथा तत्र स्पेलिङ्ग् व्यत्यासः भवति चेत् केचित् आकारार्थं डबल् ए लिखन्ति, केचित् एकमेव लिखन्ति। अतः यावत् अल्पं शक्यं तावत् लिखन्ति। इदानीं इदमपि एकमुदाहरणं शाकुन्तल इति वर्तते। अत्र पश्यन्तु, अयं ग्रन्थः अत्र वर्तते। अस्य स्थानं सूच्यते अनेन। पश्यन्तु, संस्कृत डाक्युमेण्ट्स् इति फोल्डर् वर्तते, तस्य अन्तः कालिदाससंस्कृत इति फोल्डर् वर्तते, तस्य अन्तः कालिदाससंस्कृत डाक्युमेण्ट्स् इति, तस्य अन्तः इमे ग्रन्थाः सन्ति। सर्वे PDF ग्रन्थाः यथा पश्यन्ति भवन्तः। इदानीम् आवश्यकं चेत् तत्र गत्वा वयं पठितुं शक्नुमः। तदपि एकम् उदाहरणम् अत्र यथा स्वीकृतमेव वर्तते। इदानीम् अवधानकलापि आवश्यकी। तत्र कुत्र आसीत् संस्कृत डाक्युमेण्ट्स्, कालिदास संस्कृत डाक्युमेण्ट्स्, अत्र यथानुकूलं तस्य विस्तारः ज्ञातुं शक्यते। तत्र आद्य 75 पृष्ठानि सन्ति। तत्र यथा कथञ्चित् तत्र अग्रे तत्र पठितुं शक्नोति। अयम् एकः अस्य उपयोगः। यदा पुणेनगरे एवम् आसीत्, कश्चन आगत्य पृष्टवान्, अहं PhD कुर्वन्नस्मि, कञ्चित् श्रौतसूत्रम् आश्रित्य। तत्र श्रौतसूत्रं वर्तते वा इति। यदा मार्गणं कृतं, तत्रापि तेन महोदयेन एकः ग्रन्थः पृष्टः आसीत्। अत्र प्रायः बहुषु ग्रन्थालयेषु एतावन्तः श्रौतसूत्रग्रन्थाः न भवन्त्येव। हिरण्यकेशी श्रौतसूत्रं, तत्र प्रश्नाः, तत्र एवं तत्र बहवः प्रश्नाः सन्ति। सर्वं हिरण्यकेशी एव जातं खलु। अनन्तरं अपरमपि एवम् अग्रे वयं सर्च् कुर्मश्चेत् बहवः गृह्यसूत्राः, बहवः श्रौतसूत्राः। अत्र अस्माकं कल्पना न स्यात् तावन्तः अत्र ग्रन्थाः सन्ति। वराहश्रौतसूत्र, आश्वलायनश्रौतसूत्र, जैमिनीयश्रौतसूत्र इत्यादि इत्यादि इत्यादि। इदानीं संस्कृतज्ञानां साक्षात् सङ्गणकस्य उपयोगः, तेषां स्वीये अध्ययने, अध्यापने, संशोधने च सङ्गणकस्य उपयोगः अनेन बहुधा कर्तुं शक्यते।
तत्र तत्र सेमिनार् मध्ये गोष्ठीषु कञ्चन विषयमाश्रित्य लेखः तदेयः वर्तते, पाठनं करणीयमस्ति, तदा अस्य साहाय्येन बहवः विषयाः स्वीकर्तुं शक्यन्ते। यः ग्रन्थः कः ग्रन्थः वर्तते इति दर्शनं जातम्। इदानीं रामायणम् उद्घाटयामि। यदा सर्वत्र स्थापनं भवति तदा आरम्भे कः महोदयः कस्याः संस्थायाः द्वारा इदं सर्वं कारितवान् इत्यादि विवरणम्। अनन्तरम् अग्रे पश्यन्तु, समग्ररामायणं वर्तते। प्रतिपङ्क्ति अत्र संख्या अस्ति, काण्डसंख्या, अनन्तरम् अङ्कत्रयम् अध्यायसंख्या, अङ्कत्रयं श्लोकसंख्या। प्रतिपङ्क्ति इन्फार्मेशन् वर्तते। ए बी सी डी इति चतुर्णां पादानां सङ्केताः। ए नाम पूर्वार्धः, सी नाम उत्तरार्धः, एवं भवितुं शक्यते। इदानीं रामायणे वयं जानीमः रामायणे वर्तते इति। तत् कथं सर्च् करणीयं भवन्तः जानन्ति। तत्र फैण्ड् गत्वा इदानीं सा मन्थरा विषये तस्याः उल्लेखः कुत्र वर्तते? मन्थराम् अभ्यसूदेत्। इदानीं कुत्र वर्तते इति प्रथम बालकाण्डे 24तमे अध्याये 17 श्लोके उत्तरार्धे मन्थराशब्दः वर्तते। अग्रे अग्रे फैण्ड् कुर्मश्चेत् यद्यद् अग्रे वर्तते तत् आगच्छति। इदानीं मन्थरायाः पात्रचित्रणं करणीयं। रामायणगोष्ठी वर्तते। वयं सामान्यतः किं कुर्मः, पुस्तकं स्वीकुर्मश्चेत् केवलं बालकाण्डे यत्र वर्तते तत्रैव। इदानीम् अत्र पश्यन्तु, अयोध्याकाण्डेपि वर्तते, बालकाण्डेपि वर्तते, तस्याः उल्लेखः अयोध्याकाण्डे वर्तते। अनन्तरं कुत्रचित् युद्धकाण्डे भवेत् नाम पश्यामः मन्थरायाः उल्लेखः केवलम् अयोध्याकाण्डे एवं बालकाण्डे वर्तते। इदानीम् अस्माभिः मन्थरा इति दत्तं। यदि अत्र मन्थरा इदानीं किं भवति, केवलम् आकारान्त मन्थरा शब्दः भवेत् चेदेव पश्यति। इदानीं मन्थरया इत्यादि भवति चेत् न पश्यति। अतः केवलं मन्थ इति दत्वा पश्यामः। अत्र तु मन्थनं वर्तते। एवं युद्धकाण्डे पश्यन्तु, युद्धकाण्डे मन्थरायाः उल्लेखः वर्तते। इदानीं मन्थरायाः विषये रामायणे कुत्र कुत्र केन केन किं किं कथितम् इति दर्शनार्थम् इदानीं तदा मन्थरायाः नाम श्रुतम् आगतम्। अत्र कश्चन दिवस्तपूज्याम् अस्ति, मन्थरां पापनिश्चयान्ति। युद्धकाण्डे कश्चित् तां निन्दति, सा कः निन्दति, कुतः निन्दति इत्यादि इत्यादि तस्याः विषये बहु अमूल्याः विषयाः एवम् अस्माभिः स्वीकर्तुं शक्यन्ते। एवम् अत्र समग्ररामायणे सर्च् कर्तुं शक्यते। एकं विषयं वदामि। सः श्लोकः भवद्भिः पठितः स्यात्। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते इति अयं श्लोकः। कदाचित् अयं रामायणश्लोकः खलु, अत्र द्रष्टव्यम् इति। अदेव नास्ति अयं श्लोकः रामायणे नास्ति, नाट् फौण्ड्। अत्र प्रदर्शयति नास्ति चेत् नाट् फौण्ड्। अयं श्लोकः न रामायणस्थः
नापि ज्ञातः कुत्रत्यः अयं श्लोकः भवतु। एवं समग्ररामायणे कर्तुं शक्यते, महाभारते सर्च् कर्तुं शक्यते। एवम् अत्र 10 उपनिषदः सन्ति। इदानीं किञ्चित् वाक्यम् आवश्यकं। देहनानास्ति किञ्चन इति विषये कठोपनिषदि वर्तते, बृहदारण्यकोपनिषदि वर्तते। सामान्यतः किं कुर्मः, एकाम् उपनिषदं पठामश्चेत् तत्रत्यमेव वाक्यं परिशीलयामः। अस्य साहाय्येन एका एव पङ्क्तिः कुत्र कुत्र आगता समग्रस्य अध्ययनं कर्तुं शक्यते। एतत् सञ्चिकायाः अन्तः गत्वा यत् कर्तुं शक्यते तस्य विवरणं। ह्यः भवद्भिः टर्मिनल् उद्घाटितं खलु, तत्र गत्वा इतोपि अद्भुताः अंशाः द्रष्टुं शक्यन्ते। एतेषां विरक्तिः यथा CD SH इति आदेशाः दत्ताः, तथा ग्रेप् इति एकः आदेशः वर्तते। इदानीं हनुमतः उल्लेखः रामायणे प्रथमवारं कुत्र अस्ति दर्शनम्। अत्र यद्यपि सम्यक् न दृश्यते, तत्र इण्डिया कृत्वा टङ्कनं कृतं, तत्र सम्यक् न दृश्यते, परन्तु सङ्गणकस्य कृते अनन्तरं न उ म आ दर्शनं तथा वा भवतु। अत्र पश्यन्तु किं कृतमिति। अस्य आदेशस्य परिचयः विरक् इति आदेशः। अनन्तरं कोट् भवति खलु, द्वयोः मध्ये अपेक्षितं पदं टङ्कनीयं। कस्मात् ग्रन्थः, तस्य ग्रन्थस्य नाम। अनन्तरम् एतद् यत् चिह्नं वर्तते, अस्य अर्थः इदं भवान् अत्र स्थापयतु। कुत्र स्थापयतु? टेम्प् इति मया सञ्चिकायाः न वदति। इदानीं टेम्प् नाम्ना एका सञ्चिका निर्मीयते, यत्र आदेशस्य उत्तरं स्थापयामः। अयमेकः अभ्यासः, यत् प्रथमतः सर्वं टेम्प् मध्ये स्थापनीयं। तदा बहु कार्यं कुर्मः वयं। हनुमान् इति मार्गणं क्रियते, तदा हनुमान् इति फैल्, मन्थरा फैल्। अनन्तरं 15 दिनानन्तरम् अस्माकं गणके बहवः ग्रन्थाः निर्मीयन्ते। अतः अयमेकः अभ्यासः करणीयः, यत् टेम्प् फैल् मध्ये स्थापनीयम्। अनन्तरम् आवश्यकं चेत् रीनेम् कर्तुं शक्यते। आदेशः दत्तः क्षणार्धे अयं ग्रन्थः इदानीं निर्मितः, टेम्प् फैल् उद्घाटयामि। इदानीं पश्यन्तु, आश्चर्यकरं बालकाण्डे हनुमतः उल्लेखः वर्तते। हनुमान् इति। अनन्तरं किष्किन्धाकाण्डे 20 आरभ्य अग्रे स्थलेषु वर्तते। प्रतिवारं वर्तते इति अत्रापि द्रष्टुं शक्यते। अग्रेपि आहत्य सेञ्चुरि 100वारं हनुमा इति, हनुमता इत्यादि तु बहुवारं भवितुम्। हनुमान् इति मया मार्गं कृतं तस्य। एवं ग्रेप् साहाय्येन एकस्मिन् ग्रन्थे यद्यद्वर्तते तत्सर्वम् एकत्र स्थापयति। इदानीं पूर्वं दृष्टं सञ्चिकाम् उद्घाट्य तत्र सर्च् कृत्वा अग्रे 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 गम्यते चेत् पृथक् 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 द्रष्टुं शक्यते। अत्र तु युगपत् एकस्य उल्लेखः द्रष्टुं शक्यते इति अयं व्यत्यासः। पूर्वमित् प्रदर्शितं सञ्चिकाम् उद्घाट्य तत्र मार्गणं तत् विण्डोस् मध्येपि कर्तुं शक्यते। परन्तु एतत् ग्रेप् इति वर्तते, अत्र लिनक्स् मध्ये एतत् इन्बिल्ट् भवति।
तस्य पृथक् स्थापनं सेट्टिङ्ग् इत्यादि तस्य आवश्यकता एव नास्ति। 163 हनुम इति शब्दः रामायणे एतावत् वारं वर्तते। इदानीं पश्यन्तु, वयं क्रीडां कुर्मः। इदानीं महाभारते युधिष्ठिरस्य उल्लेखः कियद्वारं एवं क्रीडा कस्य कस्य उल्लेखः कियद्वारं वर्तते। अस्य कृष्णशब्दः वर्तते, तत्र वासुदेवस्य उल्लेखः इति शब्दः एतावद्वारं। भीम इति शब्दं ददामश्चेत् भीमः भयङ्करः इत्यस्य अर्थेपि स्यात्, युधिष्ठिर अनुजस्य विषयेपि स्यात्। पदानां मार्गणं केद्वारम् आगतम् इत्यादि इत्यादि अत्र अत्यन्तं वेगेन कर्तुं शक्यते। इदानीम् अन्यदेकम् उदाहरणं पश्यामः। केरलस्य उल्लेखः रामायणमहाभारतेव वर्तते। एतावत्पर्यन्तं मयापि न दृष्टं, तत्रैव इदानीं स्मृतं। पश्यामि निश्चयेन भवितुमर्हति। रामायणं महाभारतम् अत्र पश्यन्तु, अत्र नियमः नास्ति यत् एक एव ग्रन्थः देयः। बहवः ग्रन्थाः अपि अत्र स्थापयितुं शक्नुमः। अत्र पञ्चवारम् अस्ति। WC इति एकः आदेशः वर्तते, वर्ड काउंट इति, तस्य साहाय्येन रामायणे एकवारं, महाभारते चतुर्वारं। देवान्ध्रांश्च पुण्ड्रांश्च चोलान् पाण्ड्यान् सकेरलान् इति रामायणे केरलैः केरलाः केरला अस्ति महाभारते पञ्चवारम्। पश्यन्तु, एतादृशाः बहवः ग्रन्थाः अस्माकं सविधे सन्ति। आयुर्वेदसम्बन्धिनः ग्रन्थाः सन्ति, एवं पुराणानि सन्ति। इदानीं तु PDF रूपेण सन्ति। यदि एवं सर्च् कर्तुम् अवकाशः भवति सर्वेषां ग्रन्थाः, तदा वयं संस्कृतसंस्थाः इतरजनैः सह मेलयितुं प्रभवामः। वयं साध्यमानम् एकं फलकं स्थापयितुं शक्नुमः। भवन्तः प्राचीनसंस्कृतवाङ्मये भवत्सम्बन्धिनः विषयान् द्रष्टुम् इच्छन्ति चेत् अत्र अवकाशः अस्ति। कोऽपि समाजशास्त्रीयः टौन् प्लानिङ्ग् विषये PhD कुर्वन् अस्ति, भवेत्। प्राचीनसंस्कृतवाङ्मये पट्टणनिर्माणादिविषये किम् उक्तम्? इदानीं तु नास्ति अस्माकं, सर्वं PDF रूपेण वर्तते, कोऽपि टेक्स्ट् रूपेण वर्तते। कौटिल्यस्य अर्थशास्त्रं वर्तते इति भावयामः। रामायणादिषु राजनीतिः वर्तते, तत्र पट्टणम् इत्यादि इत्यादि दीयते चेत्, यदि सः स्वीये PhD प्रबन्धे एकमध्यायम् अथवा 5 पुटपर्यन्तं संस्कृतवाङ्मयस्य उल्लेखं करोति, तर्हि तस्य प्रबन्धस्य मौल्यं बहु अभिवर्धते। एवं अस्माकं संस्कृतसंस्थाः द्वीपरूपेण सन्ति, सर्वेभ्यः पृथक् सन्ति। ताः संस्थाः सर्वैः सह योजयामः। सर्वे यथा पुनः पुनः संस्कृतसंस्थाः प्रति आगच्छेयुः, तथा वयं ई-लैब्ररी द्वारा कर्तुं शक्नुमः। साक्षात् युगपदेव शीघ्रं कर्तव्यम्। अनन्तरं ये संस्कृतं पठितुम् इच्छन्ति, इदानीं ये पठन्ति, तेषाम् आनुकूल्याय
ह्यः यत् सर्वं प्रदर्शितं टूल्स् वर्तते, इदं वर्तते, विषये वर्तते, तत्सर्वं ये इदानीं संस्कृताध्ययने प्रवृत्ताः संस्कृतविषये ज्ञातुम् इच्छन्ति तेषां कृते, इदं तु सर्वेषां कृते वयं कर्तुं शक्नुमः। इदानीम् अत्र अस्माकं सविधे तत्र पूर्णप्रज्ञा संशोधनमन्दिरम् इति वर्तते। तत्र पुराणानां विषयानुक्रमणिका, केवलं न पुराणानि समग्राणि, पुराणानां विषयानुक्रमणिका टङ्किता वर्तते। तत्र वयं गत्वा पुराणेषु कोऽपि विषयः आवश्यकश्चेत् मार्गयितुं शक्नुमः। इदानीं पुराणे कश्चन विषयः उच्यते, यः लेख्यते कियद्वारमस्ति? अत्र पश्यन्तु, एवं भवति। प्रथमतः पुराणस्य नाम कान्तपुराणस्य तत्र स्कान्दपुराणे बहुवारं वर्तते। प्रथमतः आगच्छामः। अग्निपुराणे वर्तते, पूर्वपुराणे द्विवारं, गरुडपुराणान्तर्गत ब्रह्मकाण्डे, देवी भागवते, नरसिंहपुराणे, पद्मपुराणे कारादिक्रमेण दीयते, अन्ते स्कान्दपुराणे। शताधिकवारं सृष्टिविषयः वर्तते तत्र तत्र तेषु पुराणेषु। इदानीं पुस्तकम् अत्र केवलं विषयानुक्रमणिका। यदि पुराणे मार्गणं कुर्मः सहस्राधिकवारं सृष्टिशब्दः भवति। विषयानुक्रमणिकां दृष्ट्वा यदस्माभिः अपेक्षितं वर्तते तत् पुस्तकेषु अथवा साफ्ट् कापि वर्तते तत्र द्रष्टुं शक्नुमः। एवं अस्य एका लैब्ररी, अस्य उपयोगः अस्माभिः दृष्टः। इदानीं भावयामः टेक्स्ट् फैल् नास्ति, केवलं PDF वर्तते, तदा एवं कर्तुं तथा तत् सर्चेबल् नास्ति बहिस्तः। परन्तु तत्र एकम् आनुकूल्यं वर्तते, वयम् अग्निपुराणम् उद्घाटयामः। एतत् PDF फैल् वर्तते। एतावत् कर्तुं शक्यते। यदि वयं जानीमः अस्मिन् ग्रन्थे वर्तते तर्हि अत्रापि मार्गणस्य अवकाशः भवति। कंट्रोल F क्रियते चेत् तत्र फाइण्ड् इति भवति। तेन अत्र गत्वा कापी कृत्वा इदानीं तेन मार्गं येन इत्यस्य फाइण्ड् नेक्स्ट् यद् चेत् यत्र यत्र येन येन इति वर्तते तत् भवति। इदानीं
कश्चन शब्दः आवश्यकः, सः शब्दः न ज्ञायते, विश्वामित्र इति मार्गणीय न लभ्यते, तत् किं करणीयं, यत्र बी वर्तते तत् कापि कृत्वा पूर्वमेव कृत्वा करणीयं भवति। परन्तु एकः मार्गः वर्तते, एकस्मिन् ग्रन्थे मार्गं कर्तुं शक्यते। यथा गृहपादेशस्य साहाय्येन नानाग्रन्थेषु विद्यमानाः विषयाः द्रष्टुं शक्यन्ते, तथा अत्र न स्यात्, परन्तु एकस्मिन् ग्रन्थे मार्गं कर्तुं शक्यते। इदानीं सर्वत्र स्थापितं महोदय? सर्वत्र स्थापितं। आम्, तर्हि इदानीम् अस्य प्रयोगं प्रारभामः। तावत् मूलतः स्थूलतः जातम्। इदानीं भवन्तः अत्र गत्वा एतावत्पर्यन्तं यद्यत् उक्तं ते अस्माकं पुस्तकेपि तद्विषयः वर्तते। इदानीं प्रयोगं प्रारभन्तः। इदानीम् अत्र तु यद्दीयते तदेव स्वीकृतं। तत्र तु भगवत् इत्येते भगवान्, भगवन्तं, भगवत्सु तत्सर्वं तादृशमेकं निर्मितमस्ति, तदपि अस्य अन्ते इति मार्गं कृत्वा केवलं पञ्चदिनपर्यन्तं ततोपि अग्रे अपि इदानीं कर्तुं शक्नोमि इति उक्तम्। एवम् अस्य महः अवकाशः वर्तते, अति उपयोगाय वर्तते। इदानीम् एतस्य दर्शनानन्तरं श्रवणानन्तरं का सम्भावनाः भवतां मनसि आगताः? भवन्तः किं कर्तुम् इदानीं स्मारयन्ति? वदन्तु। का सम्भावना? इदानीम् आलोच्य वदन्तु। सङ्कोचः मास्तु। पाठ्यपुस्तके श्लोकाः भवन्ति, रामायणाद्वा महाभारताद्वा अन्यान्यग्रन्थाः, तद्वयं मूलग्रन्थान् तत्र दर्शयितुं शक्यते। पश्यतु, भवान् यं श्लोकं पठति सः श्लोकः रामायणे अत्र सा एका सम्भावना। वदतु, उच्चैः वदतु। एतदेव करणीयं। सर्वैः यथा इदानीं कोऽपि जपान् देशीयः महाभारतं स्वीकृत्य टङ्कनं कृत्वा अन्तर्जाले स्थापितवान्। विकिपीडिया तस्य संस्कृतविभागः वर्तते, तस्यापि विकि सोर्स् इति एकः विभागः वर्तते। तस्य कार्यं बहुधा संस्कृतभाषया क्रियमाणमस्ति। तत्रापि वयं क्रीडामश्चेत् तत्र अन्यस्थलेषु विकिसोर्स् मध्ये स्थापनस्य च अयं व्यत्यासः। विकिसोर्स् मध्ये स्थाप्यते चेत् यदा वयं सर्च् कुर्मः गूगल् इत्यादि, तस्य पदस्यापि अन्वेषणं विकिसोर्स् मध्ये भवति चेत् तदपि दर्शयति। तस्यापि उक्तं वर्तते, न निराकरोमि। प्रथमतः something is better than nothing. किञ्चित् द्वयम् आगच्छति।
बहवः प्रकाराः भवन्ति तथा यूनिकोड मध्ये वयं दातुं शक्नुमः। अत्र ग्रेटिल् इति अन्तर्जालपुटे किञ्चित् केन्द्रं वर्तते। तत्रत्य ग्रन्थाः महाभारतस्य कुत्र मार्गणं करोमि। इदानीम् एकं प्रातिनिध्यं करोमि। किञ्चित् प्रातिनिधिकं वदन्तु महाभारते मार्गणाः। विशेषशब्दः कस्मिन् लिङ्गे वर्तते? सामान्यतः तत्र आवश्यकं भवति, आवश्यकं न भवति। कुतः एतद् इण्टेलिजेण्ट् वर्तते। रूपाणि सन्ति, तानि सर्वाणि कृत्वा कार्यम् अधिकं वर्तते। एतद् निर्णीयमानं वर्तते। कदाचित् काचित् स्यात् पश्यामः। विशेषशब्दस्य सर्वाणि रूपाणि दत्तानि। एते रूपाणि तत्र अस्माभिः सूचिते ग्रन्थे कुत्र सन्ति? विषयेण रज्ज्वापातेन परिप्रेक्ष्यामि जीवितम्। एतत् नाम अस्ति महाभारतस्य 12 पर्वणि। इदानीम् एतावत् पश्यति, तत्र मोर् इति वर्तते। तत्र पश्यतु, एकैकस्यां सञ्चिकायां कियद्वारम् आगतम् इति। टोटल् अकरेन्सेस् 1, 3, 15 एवमेव एतावत् वर्तते। यदि बहु वर्तते तर्हि नेक्स्ट् पेज् इति सूचयति। अत्र एकस्मिन् फैल् मध्ये एतावद्वारमस्ति। अत्र मोर् इति गत्वा तत्र नोदनं करणीयम्। इदानीं सा सञ्चिका उद्घाट्यते। आदिपर्वणः तत्र अस्माभिः विषय इति दत्तं, तत्र विष्णुः यत्र यत्र तेषां प्रातिपदिकरूप एतत् प्रातिपदिकों में वो नहीं दिखाता है, यहाँ तो लिखा है। सर्वं करणीयं वर्तते। एतत् एकं दर्शनीयमासीत्। क्रमेण एतत् संस्कृतक्षेत्रस्य बहु अमूल्यं योगदानं ददाति। एतत् सर्वथा एतत् सिद्धिः। इदानीं भवन्तः इदानीं निर्मीयमानं इदं पदम् अस्मात् स्थापयति। सहस्रवारं गत्वा अस्माभिः एकं ड्रैव् डिलीट् करणीयमस्ति।
नाम फ्री स्पेस् अपेक्षितमस्ति। कुतः एतत् इत्युक्ते यदि स्थलं नास्ति चेत् कथं तत् अन्यत् आगत्य तत्र स्थातुं शक्नोति? एवं खलु विण्डोस् मध्ये सम्पूर्णं डेटा अस्ति, उबुण्टु स्थापनीयम् इत्युक्ते आदौ एव लिखितमस्ति किम् इति 4 GB हार्ड् डिस्क् एवं 512 MB रेम्। अतः आदौ अस्माभिः तत्र गत्वा विण्डोस् उद्घाट्य तत्र मै कम्प्यूटर् इति भवति, तत्र रैट् क्लिक् क्रियताम्, क्रियते चेत् मेनेज् इति आगच्छति, तत्र क्लिक् करणीयम्। एवं क्लिक् क्रियते चेत् एवं दर्शयति। तदधः लिखन्ति चेत् लिखितुं शक्नुवन्ति। तत्र मै कम्प्यूटर् रैट् क्लिक् मेनेज् तत्र क्लिक् क्रियते चेत् एवम् आगच्छति। तत्र एवम् अधः आगत्य डिस्क् मेनेज्मेण्ट् इति अस्ति। मै कम्प्यूटर् रैट् क्लिक् manage. एवं तत्र डिस्क् मेनेज्मेण्ट् प्रति गन्तव्यम्। एवं डिस्क् मेनेज्मेण्ट् एवं आगच्छन्ति चेत् अत्र एवं दर्शयति, नाम CD इति अनन्तरं हरितवर्णेन तावत् एवं दृश्यते, एवं दर्शयति। अत्र C इत्युक्ते विण्डोस् मध्ये C ड्रैव्, तत्र किञ्चित् डेटा भवति। एवं D इत्युक्ते अपि कश्चन डेटा अस्माभिः स्थाप्यते, एवं EF इत्यादिकं भवति। अत्र D अन्तरा किमपि नास्ति, D ड्रैव् अन्तरा किमपि नास्ति इति कृत्वा अत्र फ्री स्पेस् तत्र लभ्यते। यदि अत्र फ्री स्पेस् इति न दर्शयति तर्हि न्यू वाल्यूम् इति किमपि भवति, न्यू वाल्यूम् अथवा ईवा इत्यपि किमपि भवति। तत्र रैट् क्लिक् कृत्वा अत्र आप्शन् एकं भवति, न्यू लाजिकल् ड्रैव् इत्यनन्तरं डिलीट् इति एकं डिलीट् पार्टिशन् इति दृश्यते, किञ्चित् डिलीट् पार्टिशन् इति तत् डिलीट् क्रियते चेत् एवं हरितवर्णेन आगच्छति। तत् नाम विण्डोस् मध्ये C इति अवश्यं भवेदेव, C इति यद् दृश्यते एतद् अवश्यं भवेत्। एवं D इत्यपि स्थापयन्ति। एतत् किमस्ति इत्युक्ते अत्र D अन्तरा किमपि ड्रैव् एव नास्ति, तेन डेटा किमपि न स्थापितम्, अतः एतत् फ्री स्पेस् इति दर्शयति। यदि तत्र स्थापयेत् एवं किमपि तर्हि ईवा किमपि दर्शयति। तत्र डेटा सर्वं बेकअप् स्वीकृत्य अस्माभिः तत्र गत्वा रैट् क्लिक् क्रियते चेत् डिलीट् पार्टिशन् इति आगच्छति, तत्र डिलीट् करणीयम् अस्माभिः। दृश्यते तत् भवद्भिः द्रष्टुं न शक्यते, सा क्लेशः। यदा एवं स्थापयामः तत्र आप्शन्स् पृच्छति, तत् बूट् आप्शन्स् इति भवति। बूट् आप्शन्स् इति पृच्छति, तद् एकैकस्य यन्त्रस्य एकैकं माध्यमेन भवति, तदेकं स्विच् भवति। डेल् इति अस्य यन्त्रस्य नाम। अत्र F12 इति नोदनेन आप्शन्स् दर्शयति, किमिति हार्ड् डिस्क् तः बूट् करणीयं वा उत CD तः वा उत USB नाम पेन् ड्रैव् वा किमपि एवं वा इति पृच्छति। तत्र CD स्थाप्यते चेत् CD उपरि क्लिक् करणीयं, पेन् ड्रैव् स्थाप्यते चेत् पेन् ड्रैव् उपरि क्लिक् करणीयम्। अत्र मया CD स्थापितमिति कृत्वा CD उपरि ऐसे करिए ना, स्क्रीन लोग देखेंगे। ठीक है, स्क्रीन अधुना एतद् आगतम्। अत्र पश्यन्तु, किञ्चित् समयान्तं तत्र आगच्छति। उबुण्टु प्रति गतं तत्। किञ्चित् समयं स्वीकरोति, तद् एवं स्वीकृतं। तदनन्तरम् अत्र पश्यन्तु, तत्र पश्यन्तु, ट्रै उबुण्टु अनन्तरम् इन्स्टाल् उबुण्टु
तत्र ट्रै उबुण्टु इत्युक्ते CD संस्थाप्य तत्र नुदित्वा तदन्तः गत्वा कार्यं कृत्वा आगन्तुं शक्यते। तत् स्थिरं न भवति, पर्मनेण्ट् न भवति। इन्स्टाल् उबुण्टु इति यदा नुदामः तदेव भवतां यन्त्रे तिष्ठति आन्तं यावत्। ट्रै इत्युक्ते एकवारं तत्र यदा भवन्तः गेम्स् इत्युक्ते स्थापयन्ति खलु सीडीस् चलनचित्रं वा तद् दृष्ट्वा अनन्तरं बहिः निष्कास्यते तद्वत् तद्। अतः अधुना अस्माभिः इन्स्टाल् उबुण्टु इत्यत्र क्लिक् करणीयम्। एकमेव तत्र पश्यन्तु तत्र स्थलविषये पृच्छति एवं कुत्र वयमस्ति अत्र इण्डिया मध्ये एकवारं क्लिक् कृत्वा तत् फार्वर्ड् क्रियताम् अनन्तरं फार्वर्ड् कर्तुं शक्यते। अत्र किमस्ति इत्युक्ते तत्र भवतां पत्रं दत्तमस्ति खलु भवतां कृते तत्र पश्यन्तु प्रथमसोपानम् इन्स्टालेशन् इति कृतम् अनन्तरं कण्ट्री इण्डिया इति चितम् अस्माभिः। तृतीयसोपानमस्ति कीबोर्ड् USA इत्युक्ते आङ्ग्लं वा नास्ति अन्यत् किमपि यूस् क्रियते वा चूस् युवर् ओन् इत्युक्ते एतत् सर्वम् एनेबल् भवति। भवन्तः युनैटेड् किङ्ग्डम् मध्ये वर्तन्ते इत्युक्ते तद् युनैटेड् किङ्ग्डम् कीबोर्ड् किमपि अधुना तावत् सामान्यरूपेण USA इत्येव क्रियते। एवम् अतः सजेस्टेड् आप्शन् इत्येव क्लिक् क्रियते तदनु फार्वर्ड्। तत्र सजेस्टेड् आप्शन् USA इत्येव भवति। तत्र किं करणीयम् इत्युक्ते बेक् गच्छन्तु USA इत्येव भवति सामान्यरूपेण। भवताम् अन्यत् किमपि अधुना टर्किश् इत्युक्ते टर्किश् कीबोर्ड् अनन्तरं यत्किमपि फ्रेञ्च् कीबोर्ड् किमपि इन्स्टाल् कर्तुं शक्यते। सामान्यतया डीफाल्ट् तद् USA इत्येव भवति। यतः वयं फ्रेञ्च् तत्सर्वं न जानीमः अतः सामान्यतः USA इत्येव क्रियते। तदनन्तरं फार्वर्ड् क्रियते सेलेक्ट् कृत्वा अत्र पश्यन्तु चतुर्थसोपानं पत्रे किं लिखितमिति पश्यन्तु। सोपानेऽस्मिन् किञ्चित् जागरूकतया द्रष्टव्यम्। अस्मिन् सोपाने एव किञ्चित् जागरूकतया द्रष्टव्यं। कुतः? यतोहि एतस्मिन् यन्त्रस्य विभाजनविषये सूचनाः प्रदेयाः। विभाजनविषये पार्टिशन्स् विषये अस्माभिः सूचनाः प्रदेयाः वर्तन्ते। तत्र प्रथमविभागः वर्तते अत्र पश्यन्तु एतत् प्रथमविभागः इन्स्टाल् दम् सैड् बै सैड् चूसिङ्ग् बिट्वीन् दम् ईच् स्टार्टअप्। अस्य विषये किं लिखितं पश्यन्तु। इन्स्टाल् उबुण्टु सैड् बै सैड् इत्यत्र उबुण्टु इति यन्त्रम् अन्यद् यन्त्रं यथा विण्डोस् आपरेटिङ्ग् सिस्टम् साकं स्थापयितुं शक्यते। नाम द्वयमपि एकवारं स्थापयितुं शक्यते। एतदेक प्रथमसोपानस्य। द्वितीयं किमस्ति? एरेस् यूस् द एण्टैर् डिस्क् इत्युक्ते अत्र यदि क्लिक् क्रियते तर्हि उबुण्टु इति यन्त्रम् अन्यत् आपरेटिङ्ग् सिस्टम् यदा विण्डोस् इत्यादि निष्कास्य यद्यदस्ति विण्डोस् मध्ये तत्सर्वं निष्कास्यते। एवं क्लिक् क्रियते चेत् तर्हि उबुण्टु मात्रं स्थापयति तत्सर्वं गच्छति। एतद् द्वितीयं सोपानं। तृतीयमस्ति अत्र क्लिक् क्रियते चेत् इन्स्टाल् उबुण्टु इन् कण्टिन्यूस् फ्री स्पेस् इत्येतत् यन्त्रे विद्यमानं यत् सर्वाधिकं रिक्तस्थलं दृष्ट्वा उबुण्टु इति स्थापयति। अस्य अर्थः कः इत्युक्ते विण्डोस् मध्ये अस्माभिः एकं ड्रैव् डिलीट् कृतं। विण्डोस् मध्ये एकं ड्रैव् रिक्तं कृतम् अस्माभिः तत्र कर्तुम् एतद् उपयुज्यते। तदेव भवति विण्डोस्। तत्र यत् ड्रैव् अस्ति तत्र किमपि 100 GB वा किमपि रिक्तं वर्तते तत्र उबुण्टु इन्स्टाल् करोति।
यन्त्रं चतुर्थ विभाग Who are you? What is your name? भवतां नाम किम् अस्ति? तत् किमपि यन्त्रस्य ओनर् कः इत्युक्ते सूर्यप्रकाश महोदय, अतः तस्य नाम स्थापयामि सूर्य इति। अनन्तरं तदेव उपरि यद् लिखितं तदेव अत्रापि आगच्छति। लागिन् मध्ये तदेव द्रष्टुं शक्नोति वा? नास्ति, तत्र सूर्य इति अपेक्षया अन्यत् किमपि स्थापयितुं शक्यते। सूर्य इति मास्तु अनन्तरं प्रकाशः वा किमपि लागिन् मध्ये यदा भवतां यन्त्रेषु आदौ यदा ओपन् क्रियते, भवन्तः यदा ओपन् कुर्वन्ति तदा किं दर्शयति? सिप् इति दर्शयति। तद्वत् किं द्रष्टुमिच्छति तत्र लागिन् मध्ये? नाम वा नास्ति चेत् अन्यत् किमपि वा इति। तर्हि सूर्य इत्युक्ते सूर्यः नास्ति, तत्र प्रकाशः इत्युक्ते प्रकाशः, यत्किमपि भवताम् इच्छा तदनुगुणं कर्तुं शक्यते। अत्र पास्वर्ड्, भवताम् अभीष्टं पास्वर्ड् अन्येषां कृते यदा उपयोगाय न भवेत् तद्वत्। मया अत्र पास्वर्ड् स्थापितम्। अत्र वारद्वयं करणीयम्। एकं तावत् अस्माभिः एण्टर् क्रियते, आदौ प्रथमवारम् अत्र अस्मिन् पार्श्वे, द्वितीयवारम् अत्र अस्मिन् पार्श्वे। अनन्तरम् अत्र नाम किम् अपेक्षितं? कम्प्यूटर् नाम सूर्य लाप्टाप् इति अस्ति, सूर्य इत्यपि स्थापयितुं शक्यते, किमपि स्थापयितुं शक्यते, अतः मया सूर्य इत्यपि स्थापितम्। अनन्तरम् अत्र सोपानत्रयं वर्तते। लागिन् आटोमेटिकलि इत्युक्ते भवन्तः यदा उबुण्टु इन्स्टाल् कुर्वन्ति तर्हि साक्षात् दर्शयति तत्सर्वं। सिप् इति यदा अधुना दृश्यते खलु, एण्टर् कृत्वा पास्वर्ड् कृत्वा अन्तः गच्छन्ति, तत् करणस्य अपेक्षा नास्ति। एवं यदि क्लिक् क्रियते चेत् तस्य उपरि, अनन्तरं द्वितीयसोपाने रिक्वैर् मै पास्वर्ड् टु लागिन्। यदा यदा भवन्तः अग्रे गच्छन्ति तदा पास्वर्ड् पृच्छति। यदा सिप् इति यदा आन् कुर्वन्ति सिप् इति आगच्छति, तत्र पास्वर्ड् स्थापयित्वा एव अनन्तरम् ओके इति नोदनीयं। तदनेव भवन्तः अन्तः गन्तुं शक्नुवन्ति, नास्ति चेत् नास्ति। एतत् तस्य एतत् तृतीयं सोपानमस्ति। एतत् किं भवति इत्युक्ते साक्षात् लागिन् कुर्वन्ति, होम् फोल्डर् इति यदा भवति तत्रैव नयति साक्षात्। एतत् डेस्क्टाप् अस्ति खलु, तत्र न दर्शयति, साक्षात् होम् फोल्डर्। होम् फोल्डर् इत्युक्ते तत्र सी यदा विण्डोस् मध्ये भवति तद्वत् तत्र होम् फोल्डर् इति व्यवहारः। एवम् अधुना मया रिक्वैर्ड् मै पास्वर्ड् टु लागिन्। यदा यदा अहम् अन्तः प्रवेष्टुम् इच्छामि तदा अवश्यं पृच्छतु पास्वर्ड् स्थापयतु इति। एवम् अनन्तरं फार्वर्ड् कृतं खलु, तदेकवारं दर्शयति। लाङ्ग्वेज् किं सेलेक्ट् कृतम्? इङ्ग्लिश् इति। कीबोर्ड् किं? USD। नाम किं? सूर्य इति। अनन्तरं लोकेशन् एशिया कोलम्बो तत् किञ्चित् जातम्। एवम् एतत् सर्वं कृत्वा इन्स्टाल् इत्युपरि नोदनीयम्। एतत् सर्वं समीचीनं चेत् नास्ति चेत् पुनः बेक् गन्तव्यम्। एतत् समीचीनम् इति कृत्वा मया इन्स्टाल् कृतम्। अधुना प्रासेस् प्रचलति। तद् यन्त्रानुगुणं सामान्यतया ऑटोमेटिकली तद् आरम्भावस्थायामेव डिफाल्ट् स्वीकरोति, तत्रैव गच्छति, उबुण्टु प्रति एव गच्छति। अस्माभिः हैलैट् करणीयं, नास्ति विण्डोस् मध्ये कार्यं करणीयम् इत्युक्ते अधः आगत्य विण्डोस् इति सेलेक्ट् करणीयं, नास्ति चेत् तत्र यत्किमपि न क्रियते चेत् उबुण्टु मध्ये एव डिफाल्ट् गच्छति। अधुना उबुण्टु प्रति गच्छामः। सूर्य इति तत्र स्थापितं, सूर्यागतं। पास्वर्ड् दत्तम्। तद् लेखनीयम् अस्माभिः।
एतत् किमपि न भवति यदा याड् टु प्यानल् इति क्लिक् क्रियते तदेवम् आगच्छति तदन्तः तत् कर्सर् ब्लिङ्क् भवति तत्र अस्माभिः की इति स्थापयामश्चेत् तदागच्छति अनन्तरं याड् करणीयं तदुपरि दृश्यते पश्यन्तु दृश्यते वा याड् कृतं मया अनन्तरं क्लोस् क्रियतां क्लोस् कृत्वा तत्र गत्वा यद् याड् कृतम् इतः प्राक् तत्र गत्वा रैट् क्लिक् कुर्मश्चेत् तत्र एवम् आप्शन्स् दर्शयति कीबोर्ड् एक्सेसिबिलिटी प्रेफरेन्सेस् हेल्प् अबौट् एतत् सर्वम् अत्र कीबोर्ड् एक्सेसिबिलिटी प्रेफरेन्सेस् प्रति गन्तव्यं क्लिक् करणीयम् एकं क्लिक् तदा एवम् आगच्छति जनरल् लेऔट्स् एक्सेसिबिलिटी एतत् सर्वम् आगच्छति अत्र अस्माभिः किमपि नूतनं कीबोर्ड् ऐड् करणीयम् इत्युक्ते ऐड् इति नोदनीयम् अत्र देशतः एवं भाषतः एवं विभागः वर्तते बै कण्ट्री एव गच्छामः अधः आगच्छामः इंडिया अनन्तरं कंट्री इंडिया वेरियन्स् इत्युक्ते वेरैटीस् किमपि वैविध्यं भाषाः वैविध्यं वर्तते खलु इंडिया हिंदी वा अनन्तरं मलयाळं वा कन्नड वा तेलुगु वा तमिळ् वा स्क्रिप्ट्स् तत्सर्वं दर्शयति पश्यन्तु इंडिया सामान्य हिंदी इंडिया बेंगाली कीबोर्ड एवं प्रोबेटिक् बेंगाली मध्ये अवान्तरभेदः एवं गुजराती गुरुमुखी तद् पंजाबी एवम् एतत् सर्वं भवति अत्र अस्माभिः XX अपेक्षितं खलु अतः इंडियन् हिंदी XX प्रति देवनागरी इति हाँ भवति इंडिया अनन्तरं ऐड् तत्र उपरि दृष्टं वा किमपि USA इति आगतं वयं तद् एक्सेप्ट् कृतम् ऐड् कृतम् अस्माभिः USA इति डिफाल्ट् यतः प्राक् यदा इन्स्टाल् कृतं तदा एव USA इति डिफाल्ट् रूपेण भवति अनन्तरं इंडिया हिंदी XX इंडिया इत्युक्ते इंडिया किमपि भवतां प्रदेशस्य नाम